श्रीगणेशाय नमः। श्रीशारदागुरुभ्यो नमः। हरिः ओम्। हिरण्यवर्णामिति पञ्चदशस्य सूक्तस्य आनन्दकर्दमिच्चिक्लेरेरिन्दिरासुता ऋषयः श्रीर्देवता आद्यातिस्रोऽनुष्टवः पञ्चमी षष्ठे बृहते अन्त्याप्रस्तारपङ्क्तिः श्रीसूक्तपारायणे विनियोगः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये शीर्मा देवेन्दुशतां कांसोऽस्मितां हिरण्यप्राकारामाद्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव रुक्षोत बिल्वः तस्य फलानि तपसा नदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णद मे गृहात् गन्धद्वारान्तुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रेषयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्त सिघ्नानि चिक्लेतपस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यःकरिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यशुचिः प्रयतो भूत्वा जुहुयाद्याद्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् पद्मानने पद्मपूरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामां च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्र बृहस्पतिर्वर्णं धनमश्नुते वैनते यसामं पिबत रुद्रः सामं धनस्य स्वामिनो मह्यं ददातु स्वामिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा चन्द्राभां लक्ष्मीमीशानां सूर्याभां क्षेमैश्वरीं चण्डसूर्याग्निसङ्काशां श्रीमहालक्ष्मीमुपास्महे वर्षन्तु ते विभावरी दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायथाक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपणकटितटे पद्मपत्रा यथाक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणगणगजठैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां
श्रीमन्मन्दकटाक्षलब्धैर्भव ब्रह्मेन्द्र गङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा वराङ्कुशोपाशुमभेदमुद्रां करैर्वहन्तीं कमलासनस्ताम् बालार्ककोटिप्रतिभान्तनेत्रां भजेऽहमाद्यां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सरसजनलये सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीदमख्यम् विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णुप्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीर्वर्चस्य मायुष्यमारोग्यमाविधात् पवमानं महीयते धनं धान्यं पशुं बहुपत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यपापक्षतमपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रिये जातः श्रिया निर्याय श्रियं वयोजऋतृभ्यो ददाति श्रियं वसानामृतक्तमायन् भवन्ति सत्या समिधामितद्रौ श्रिय एवैनं तच्छ्रियमा ददाति सन्ततमुचावषट्कृत्यं सन्तत्यै सन्धेयत प्रजया पशुभिर्म्येवं वेद महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीकृष्णार्पणमस्तु।